विचित्रा परीक्षा। वीरपुरं नाम किञ्चन राज्यम्। तत् राज्यं वीरसेनः नाम कश्चन महाराजः पालयति स्म। धर्मसागरः तस्य मन्त्री। धर्मसागरः तु वयोवृद्धः ज्ञानवृद्धः च। अथ एकदा मन्त्री धर्मसागरः मन्त्रिपदवीतः निवृत्तिं प्राप्य अवशिष्टं जीवनं शान्त्या निश्चिन्ततया च यापनीयम् इति चिन्तयन् महाराजं विषयं निवेदितवान्। तदा महाराजः मन्त्रिणः प्रस्तावम् अङ्गीकृत्य अवदत्, अमात्यवर्य, भवतः त्रयः पुत्राः सन्ति खलु? तेषु ज्येष्ठं मन्त्रिस्थाने नियोजयिष्यामि। अत्र भवतः सम्मतिः अस्ति खलु इति। महाराजस्य वचनं श्रुत्वा मन्त्री उक्तवान्, प्रभो, ज्येष्ठस्य एव मन्त्रिस्थाने नियोजनम् इति चिन्तनं मास्तु। तेषु त्रिषु यः भवते रोचते तं मन्त्रिपदे नियोजयतु। कः मन्त्रिपदं प्राप्तुं योग्यः इति भवता सम्यक् चिन्तयित्वा निर्णयः करणीयः इति मम प्रार्थना। भवते धैर्यवान् आवश्यकः चेत् मम ज्येष्ठपुत्रं, बुद्धिशाली चेत् मम द्वितीयपुत्रं, सत्यवादी आवश्यकः चेत् तृतीयं च भवान् मन्त्रिपदे नियोजयितुम् अर्हति। त्रयः अपि विभिन्नान् गुणान् प्राप्तवन्तः अस्ति इति। तदा महाराजः आश्चर्येण पृष्टवान्, पुत्राणां स्वभावं कथं भवान् एतावत् स्पष्टं वक्तुं शक्नोति? स्वस्य एतम् अभिप्रायं किं भवान् प्रमाणीकर्तुं शक्नुयात् इति। कुतो न, अहं मम पुत्राणां कृते एकां सूचनां ददामि। कः कथं तां सूचनां पालयिष्यति इति भवान् परिशीलयतु। ततः एकैकस्य अपि स्वभावः भवता स्वयं ज्ञायते इति उक्तवान् मन्त्री। अपरस्मिन् दिने मन्त्री त्रीन् पुत्रान् अपि आहूय, पुत्राः, भवद्भिः एकं प्रमुखं कार्यं करणीयम् अस्ति। जागरूकतया मम वचनानि शृण्वन्तु। राजोद्याने एकं महत्पूर्णं पाटलपुष्पसस्यम् अस्ति। तस्मात् सस्यात् भवन्तः त्रयः अपि एकैकं पुष्पम् आनयन्तु। एतत् बहु कष्टकरं कार्यम्, यतः तस्मात् सस्यात् पुष्पस्य उत्पाटनं निषिद्धम्। पुष्पस्य उत्पाटनं भटैः दृष्टं चेत् ते उत्पाटयितारं गृह्णन्ति। यदि भवन्तः भटैः गृहीताः स्युः तर्हि भवद्भिः मुखमात्रम् उपयुज्य ततः बहिः आगन्तव्यम्। अन्यस्य कस्यापि उपयोगः न करणीयः इति उक्तवान्। त्रयः अपि तस्य वचनम् अङ्गीकृत्य पितरं नमस्कृत्य ततः निर्गतवन्तः। महाराजः समीपतः एव एतत् सर्वं पश्यन् आसीत्। सायंकालः अभवत्। त्रयः अपि रहस्येन उद्यानं प्रविष्टवन्तः। पाटलसस्यस्य समीपं गतवन्तः च। पुष्पस्य स्वीकरणानुक्षणम् एव रक्षकभटाः त्रीन् अपि गृहीतवन्तः। ज्येष्ठः उच्चैः आक्रन्दनं कुर्वन् एकस्य भटस्य हस्तं दन्तैः दष्टवान्। तस्य दंशनात् भीतः भटः हस्तं त्यक्तवान्। एषः एव सुसमयः इति मत्वा ज्येष्ठपुत्रः ततः पलायनं कृतवान्। द्वितीयः तु पुष्पं मुखे स्थापयित्वा किमपि न प्रवृत्तम् इव अभिनयन् ततः बहिः गतवान्। किन्तु तृतीयः शान्तरूपेण तथैव स्थितवान्। रक्षकभटाः तं महाराजस्य समक्षं नीतवन्तः। सः महाराजं नमस्कृत्य उक्तवान्, प्रभो, तस्मात् सस्यात् पुष्पस्य उत्पाटनं निषिद्धम् अस्ति इति अहं जानामि, परन्तु तत् कार्यं कर्तुं
परमविवेकी भवतः मन्त्री एव उक्तवान् तस्य विशेषकारणं स्यात् एव अतः तस्मात् स स्यात् एकं पुष्पं दातव्यम् इति विनयेन प्रार्थये इति। तावती काले तत्र आगतः मन्त्री महाराजम् उद्दिश्य प्रभो एतत् सर्वं दृष्टवान् खलु भवान् त्रयः अपि मुखमात्रस्य एव उपयोगं कृतवन्तः किन्तु तेषां स्वभावानुसारं तेषां व्यवहारः आसीत् एकेन हिंसार्थम् अपरेण बुद्धेः उपयोगार्थम् तृतीयेन च सत्यपरिपालनार्थं तस्य उपयोगः कृतः इति उक्तवान्। तदा महाराजः सन्तोषेण स्मितवदनः सन् उक्तवान् अमात्यवर्य भवतः त्रयः अपि पुत्राः श्रेष्ठाः एव ज्येष्ठपुत्रं सैन्याधिकारिरूपेण द्वितीयं मम आत्मसहायकत्वेन विवेकशालिनं सत्यशीलं तृतीयं पुत्रम् एव मन्त्रित्वेन च नियोजयिष्यामि इति। कथा समाप्ता।